ग्रीष्मेण देवा ऋतुना रुद्रः पञ्चदशे स्तुतम् बृहदायशसा बलम् हविरिन्द्रेव यो दधुः परुषाभिरृतुनादित्याः स्तोमे सप्तदशे स्तुतम् वैरूपेण विशौचसा हविरिन्द्रेव यो दधुः शारदे नर्तुना देवाः एकविकोशर्भवस्तुतम् वैराजेरश्रियाश्रियम् हविरिन्द्रेव यो दधुः हेमन्ते नर्तुना देवाः मरुदस्तृणवे स्तुतम् बलेन शक्वरीः सह हविरिन्द्रेव यो दधुः शैशिरे नर्तुना देवाः त्रयस्त्रिगोषे मृदग्नस्तुतम् सत्येन रेवतीः क्षत्रम् हविरिन्द्रेव यो दधुः शतमानम् भवति शतायुः पुरुषश्रतेन्द्रियः आयुष्येवेन्द्रिजे प्रतिष्ठति हरिः ओ ಎವ್ವಡು ಚಡೆ